अथ 35 सर्गः। तथा ब्रुवाणम् सौमित्रिम् प्रदीप्तमिव तेजसा अब्रवील्लक्ष्मणम् ताराधिपनिभानना नैवम् लक्ष्मण वक्तव्यो नायम् परुषमर्हति हरीणामीश्वरः श्रोतुम् तव वक्त्राद्विशेषतः नैवाकृतज्ञः सुग्रीवो न शठो नापि दारुणः नैवानृतकथो वीर न जिह्मश्च कपीश्वरः उपकारम् कृतम् वीरो नाप्ययम् विस्मृतः कपिः रामेण वीरसुग्रीवो यदन्यैर्दुष्करम् रणे रामप्रसादात् कीर्तिम् च कपिराज्यम् च शाश्वतम् प्राप्तवानिह सुग्रीवो रुमाम् माम् च परन्तप सुदुःखशयितः पूर्वम् प्राप्येदम् सुखमुत्तमम् प्राप्तकालम् न जानीते विश्वामित्रो यथा मुनिः घृताच्याम् किल संसक्तो 10 वर्षाणि लक्ष्मण अहो मन्यत धर्मात्मा विश्वामित्रो महामुनिः स हि प्राप्तम् न जानीते कालम् कालविदाम् वरः विश्वामित्रो महातेजाः किम् पुनर्यः पृथग्जनः देहधर्मगतस्यास्य परिश्रान्तस्य लक्ष्मण अवितृप्तस्य कामेषु रामः क्षन्तुमिहार्हति न च रोषवशम् तात गन्तुमर्हसि लक्ष्मण निश्चयार्थमविज्ञाय सहसा प्राकृतो यथा सत्त्वयुक्ता हि पुरुषास्त्वद्विधाः पुरुषर्षभा अविमृश्य न रोषस्य सहसा यान्ति वश्यता प्रसादये त्वाम् धर्मज्ञ सुग्रीवार्थम् समाहिता महान् रोषसमुत्पन्नः संरम्भस्त्यज्यतामयम् रुमाम् माम् चाङ्गदम् राज्यम् धनधान्यपशूनि च रामप्रियार्थम् सुग्रीवस्त्यजेदिति मतिर्मम समानेष्यति सुग्रीवः सीतया सह राघवम् शशाङ्कमिव रोहिण्या हत्वा तम् राक्षसाधमम् 100,000,000 लङ्कायाम् किल रक्षसा अयुतानि च 36,000,000 शतानि च अहत्वा तांश्च दुर्धर्षान् राक्षसान् कामरूपिणः न शक्यो रावणो हन्तुम् येन सा मैथिली हृता तेन शक्यारणे हन्तुमसहायेन लक्ष्मण रावणः क्रूरकर्मा च सुग्रीवेण विशेषतः एवमाख्यातवान् वाली सह्यभिज्ञो हरीश्वरः आगमस्तु न मे व्यक्तश्रवात् तस्य ब्रवीम्यहम् त्वत्सहायनिमित्तम् हि प्रेषिता हरिपुङ्गवाः आनेतुम् वानरान् युद्धे सुबहून् हरिपुङ्गवान् तांश्च प्रतीक्षमाणोऽयम् विक्रान्तान् सुमहाबलान् राघवस्यार्थसिद्ध्यर्थम् न निर्याति हरीश्वरः कृतासु संस्था सौमित्रे सुग्रीवेण पुरा यथा अद्यतैर्वानरैः सर्वैरागन्तव्यम् महाबलैः वृक्षकोटिसहस्राणि गोलाङ्गूलशतानि च अद्य त्वामुपयास्यन्ति जहि कोपमरिन्दमा कोट्योऽनेकास्तु काकुत्स्थकपीनाम् दीप्ततेजसा तव हि मुखमिदम् निरीक्ष्य कोपात् क्षतजसमे नयने निरीक्षमाणाः हरिवरवनिता न यान्ति शान्तिम् प्रथमभयस्य हि शङ्किता स्म सर्वाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 35 सर्गः।